प्रिय भक्त जनों, सूर्य देव ऐसे इकलौते देव हैं जिनके हम साक्षात दर्शन कर सकते हैं। सूर्य देव की कृपा जिन लोगों पर होती है उनके जीवन में खुशहाली एवं समृद्धि हमेशा बनी रहती है। सूर्य देव कभी भी अपने भक्तों को निराश नहीं करते हैं। सूर्य देव के पास जो भी सच्चे मन से जाता है वह झोली भरकर ही लौटता है। आपकी राशि में सूर्य निम्न स्तर पर है तो इस कारण से आपके जीवन में बहुत सी अनहोनी हो सकती है। आप पर पैसे की कमी हमेशा बनी रहेगी। आप कभी भी रोगों से मुक्त नहीं होंगे। आपके व्यर्थ खर्च बढ़ जाएंगे। आप पर हमेशा कर्ज बना रहेगा। सूर्य देव को प्रबल करने एवं सूर्य देव को प्रसन्न करने के लिए आपको सूर्य देव को अर्घ देने के साथ साथ उनके दिव्य चमत्कारी मंत्र का श्रवण जरूर करना चाहिए। इस मंत्र के श्रवण करने से जो भी सूर्य देव के दुष्प्रभाव आपके ऊपर हैं या आपकी राशि में है वह दुष्प्रभाव हमेशा हमेशा के लिए निष्क्रिय हो जाते हैं। आज हम सूर्य देव के दिव्य चमत्कारी मंत्र को आपको बताने जा रहे हैं जिसके कानों में पड़ते ही चमत्कारी असर होगा। आपके सभी बिगड़े काम बनने लगेंगे। पैसा चुंबक की तरह खींचा चला आएगा। यह मंत्र इतना प्रभावशाली है कि आपने इसका 108 बार या उससे अधिक बार श्रवण कर लिया तो ये रंग को भी राजा बना सकता है। मंत्र जानने से पहले आप हमारे चैनल को सब्सक्राइब कर लें और हमारी वीडियो पसंद आए तो इसे एक लाइक शेयर जरूर करें। कमेंट बॉक्स में सूर्य देव का जयकारा जय सूर्य देव लिखना ना भूले। सूर्य देव का मंत्र इस प्रकार है। उत्सव सूर्यो अगाधुदिदं मामकं वचै यथा शत्रुः सन्यस्पत्नः सपत्नः। उत्सव सूर्यो अगाधुदिदं मामकं वचै यथा शत्रुः सन्यस्पत्नः सपत्नः। उत्सव सूर्यो अगाधुदिदं मामकं वचै यथा शत्रुः सन्यस्पत्नः सपत्नः। उत्सव सूर्यो अगाधुदिदं मामकं वचै यथा शत्रुः सन्यस्पत्नः सपत्नः। उत्सव सूर्यो अगाधुदिदं मामकं वचै यथा शत्रुः सन्यस्पत्नः सपत्नः। उत्सव सूर्यो अगाधुदिदं मामकं वचै यथा शत्रुः सन्यस्पत्नः सपत्नः। उत्सव सूर्यो अगाधुदिदं मामकं वचै यथा शत्रुः सन्यस्पत्नः सपत्नः। उत्सव सूर्यो अगाधुदिदं मामकं वचै यथा शत्रुः सन्यस्पत्नः सपत्नः। उत्सव सूर्यो अगाधुदिदं मामकं वचै यथा शत्रुः सन्यस्पत्नः सपत्नः। उत्सव सूर्यो अगाधुदिदं मामकं वचै यथा शत्रुः सन्यस्पत्नः सपत्नः। उत्सव सूर्यो अगाधुदिदं मामकं वचै यथा शत्रुः सन्यस्पत्नः सपत्नः। उत्सव सूर्यो अगाधुदिदं मामकं वचै यथा शत्रुः सन्यस्पत्नः सपत्नः। उत्सव सूर्यो अगाधुदिदं मामकं वचै यथा शत्रुः सन्यस्पत्नः सपत्नः। उत्सव सूर्यो अगाधुदिदं मामकं वचै यथा शत्रुः सन्यस्पत्नः सपत्नः। उत्सव सूर्यो अगाधुदिदं मामकं वचै यथा शत्रुः सन्यस्पत्नः सपत्नः। उत्सव सूर्यो अगाधुदिदं मामकं वचै यथा शत्रुः सन्यस्पत्नः सपत्नः। उत्सव सूर्यो अगाधुदिदं मामकं वचै यथा शत्रुः सन्यस्पत्नः सपत्नः। उत्सव सूर्यो अगाधुदिदं मामकं वचै यथा शत्रुः सन्यस्पत्नः सपत्नः। उत्सव सूर्यो अगाधुदिदं मामकं वचै यथा शत्रुः सन्यस्पत्नः सपत्नः। उत्सव सूर्यो अगाधुदिदं मामकं वचै यथा शत्रुः सन्यस्पत्नः सपत्नः। उत्सव सूर्यो अगाधुदिदं मामकं वचै यथा शत्रुः सन्यस्पत्नः सपत्नः। उत्सव सूर्यो अगाधुदिदं मामकं वचै यथा शत्रुः सन्यस्पत्नः सपत्नः। उत्सव सूर्यो अगाधुदिदं मामकं वचै यथा शत्रुः सन्यस्पत्नः सपत्नः। उत्सव सूर्यो अगाधुदिदं मामकं वचै यथा शत्रुः सन्यस्पत्नः सपत्नः। उत्सव सूर्यो अगाधुदिदं मामकं वचै यथा शत्रुः सन्यस्पत्नः सपत्नः। उत्सव सूर्यो अगाधुदिदं मामकं वचै यथा शत्रुः सन्यस्पत्नः सपत्नः। उत्सव सूर्यो अगाधुदिदं मामकं वचै यथा शत्रुः सन्यस्पत्नः सपत्नः। उत्सव सूर्यो अगाधुदिदं मामकं वचै
यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सौ सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सौ सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सौ सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सौ सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सौ सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सौ सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सौ सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सौ सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सौ सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सौ सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सौ सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सौ सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सौ सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सौ सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सौ सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सौ सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सौ सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सौ सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सौ सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सौ सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सौ सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सौ सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सौ सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सौ सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सौ सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सौ सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सौ सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सौ सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सौ सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सौ सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सौ सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सौ सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सौ सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सौ सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सौ सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सौ सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सौ सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सौ सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सौ सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सौ सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सौ सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सौ सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सौ सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सौ सूर्यो अगाधुदिदं मामकं वचै
यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै
यथाशत्रुः सन्न्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्न्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्न्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्न्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्न्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्न्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्न्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्न्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्न्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्न्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्न्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्न्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्न्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्न्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्न्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्न्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्न्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्न्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्न्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्न्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्न्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्न्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्न्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्न्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्न्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्न्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्न्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्न्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्न्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्न्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्न्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्न्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्न्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्न्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्न्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्न्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्न्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्न्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्न्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्न्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्न्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्न्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्न्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्न्यस्पत्नः सपत्नः उत्सो सूर्यो अगाधुदिदं मामकं वचै
यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सौ सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सौ सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सौ सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सौ सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सौ सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सौ सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सौ सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सौ सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सौ सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सौ सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सौ सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सौ सूर्यो अगाधुदिदं मामकं वचै यथाशत्रुः सन्यस्पत्नः सपत्नः उत्सौ सूर्यो अगाधुदिदं मामकं वचै